ललिता सहस्रनाम स्तोत्रम् ध्यानम् अरुणाम् करुणाम् तरंगिताक्षी धृतपाशांकुश पुष्पबाणचापाम् अणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानी। ध्याये पद्मासनस्ताम् विकसितवदनाम् पद्मपत्रायताक्षी हेमाभाम् पीतवस्त्राम् करकलितलसद्देम पद्मांवराङ्गी सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानी। श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्रीम् ॐ ऐं ह्रीं क्लीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी च।